श्री सीतारामचंद्राभ्यां नमः। श्रीमद्वाल्मीकीय रामायणं बालकांडं पंचमः सर्गः। सर्वापूर्वमियं येषाम् आसीत् कृत्स्ना वसुन्धरा प्रजापतिम् उपादाय नृपाणां जयशालिनां येषां सगरो नाम सागरो येन खानितः षष्टिपुत्रसहस्राणि यं यान्तं पर्यवारयन् इक्ष्वाकूणामिदं तेषां राज्ञां वंशे महात्मनां महदुत्पन्नमाख्यानं रामायणम् इति श्रुतम्। तदिदं वर्तयिष्यावः सर्वं निखिलमादितः धर्मकामार्थसहितं श्रोतव्यमनसूयता। कौशलो नाम मुदितः स्थितो जनपदो महान् निविष्टः सरयूतीरे प्रभूत धनधान्यवान्। अयोध्या नाम नगरी तत्रासीत् लोकविश्रुता मनुना मानवेन्द्रेण या पुरी निर्मिता स्वयम्। आयता 10 च 2 च योजनानि महापुरी श्रीमती 3 विस्तीर्णा सुविभक्त महापथा। राजमार्गेण महता सुविभक्तेन शोभिता मुक्तपुष्पावकीर्णेन जलसिक्तेन नित्यशः। तां तु राजा दशरथो महाराष्ट्रविवर्धनः पुरीमावासयामास दिवि देवपतिर्यथा। कपाटतोरणवतीं सुविभक्तान्तरापणां सर्वयन्त्रायुधवतीम् उषितां सर्वशिल्पिभिः सूतमागधसम्बाधां श्रीमतीम् अतुलप्रभाम् उच्चाटालध्वजवतीं शतघ्नीशतसङ्कुलां। वधूनाटकसङ्घैश्च संयुक्तां सर्वतः पुरीम् उद्यानाम्रवणोपेतां महतीं सालमेखलां। दुर्गगम्भीरपरिखां दुर्गामन्यैर्दुरासदां वाजिवारणसम्पूर्णां गोभिरुष्ट्रैः खरैस्तथा। सामन्तराजसङ्घैश्च बलिकर्मभिरावृतां नानादेशनिवासैश्च वणिक्भिः उपशोभितां। प्रासादैरत्नविकृतैः पर्वतैरिव शोभितां कूटागारैश्च सम्पूर्णाम् इन्द्रस्येवामरावतीं। चित्रामष्टापदाकारां वरनारीगणायुतां सर्वरत्नसमाकीर्णां विमानगृहशोभितां। गृहगाढाम् अविच्छिद्रां समभूमौ निवेशितां शालितण्डुलसम्पूर्णाम् इच्छुकाण्डरसोदकां। दुन्दुभिर्मृदङ्गैश्च वीणाभिः पणवैस्तथा नादितां वृषमत्यर्थं पृथिव्यां तामनुत्तमां। विमानम् इव सिद्धानां तपसाधिगतं दिवि
सुनिवेशितवेश्मान्तां नरोत्तमसमावृतां ये च बाणैर्न विध्यन्ति विविक्तम् अपरापरम् शब्दवेद्यं च विततं लघुहस्ता विशारदाः सिंहव्याघ्रवराहाणां मत्तानां नदतां वने हन्तारो निशितैः शस्त्रैः बलाद् बाहुबलैरपि तादृशानां सहस्रैस्ताम् अभिपूर्णां महारथैः पुरीमावासयामास राजा दशरथस्तथा तामग्निमद्भिर्गुणवद्भिरावृतां द्विजोत्तमैर्वेदषडङ्गपारगैः सहस्रदैः सत्यरथैर्महात्मभिः महर्षिकल्पैर्षिभिश्च केवलैः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पंचमः सर्गः।